पुञ्जवर्णां करकमलधृतिष्ठां भीतियुग्मं भुजा च मणिमुकुटविचित्रालङ्कृता कल्पजालैः सकलभुवनमाता सन्ततं श्रीयै नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः स्वाहा। तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं कामस्वं पुरुषाणां स्वाहा। अश्वपूर्णां प्रथमस्यामस्तिनाथ प्रमोदिनीं श्रियं देवीमुपह्वये श्रियर्मा देवे जुषतां स्वाहा। कांसोऽस्मितां हिरण्यप्राकाराः आर्द्रां ज्वलन्ते कृत्तां तर्पयन्ते पद्मे स्थितां पद्मवर्णां कामिहोपह्वये श्रियं स्वाहा। चन्द्रां प्रभासां यशसा ज्वलन्ते श्रियं लोके देवदुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मीर्मेण स्यतां त्वां वृणे स्वाहा। आदित्यवर्णे तपसोऽभिजातो वनस्पतिस्तवभिक्षोधविल्वः तस्य फलानि तपसानुदन्तु मायान्तरायास्तवाया लक्ष्मीः स्वाहा। उपवेदेतु मां देव सकः कीर्तिस्तमणिना सह प्रातर्बोधोऽस्मि रात्रेऽस्मि कीर्तिवृद्धिं ददातु मे स्वाहा। शक्तिपासां बलां ज्येष्ठामलक्ष्मीमानस्याम्यहम् अवोदिमसमृद्धिं च सर्वाणि निर्णुत मे गृहात् स्वाहा। गन्धद्वारां दुरादर्शां नित्यपुष्टां करीषिणीं ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियं स्वाहा। मनसः काममागोदिं वाचः सत्यमसेमहे पशूनां रूपमन्यस्यामहि श्रीश्रयतां यसा स्वाहा। कर्तव्येन प्रजा भूता महिषं भवकर्तमा श्रियं वासय मे कुले मातरं पद्ममालिने स्वाहा। आपश्रयन्तु सिद्धानि चक्रे तपस मे गृहे निजदेवीर्मातरं श्रियं वासय मे कुले स्वाहा। आद्रां पुष्करणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः स्वाहा। आद्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः स्वाहा। तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यो स्वां विन्देयं पुरुषानहं स्वाहा। यस्तुतिप्रयतो भूत्वा धूयागाज्यमन्वहं शोकं पञ्चदशर्जं च श्रीकामस्य ततं जपे स्वाहा। ॐ सक्तमिव पितुना पुनन्तो यत्र धीरा मनसा वाचमक्रता अत्रासकाय सख्यानि दानते भद्रैषां लक्ष्मीर्निहितादिभासि स्वाहा।